नमोस्तुते देवी शश्वद्भक्ता सदाम्बिके रूपं देहि जयं देहि यशो देहि दिशो जोहि हिमाचलसुतानाथ संस्तुते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जोहि इंद्राणीपति सद्भाव पूजिते परमेश्वरी रूपं देहि जयं देहि यशो देहि दिशो जोहि देवी भक्तजनोद्धाम दत्तानन्ददायम्बिके रूपं देहि जयं देहि यशो देहि दिशो जोहि हर्यं मनोरमं देहि वनवृत्तनुसारिणीं रूपं देहि जयं देहि यशो देहि दिशो जोहि तारिणी दुर्ग संसार सागरस्य चलोद्भवे रूपं देहि जयं देहि यशो देहि दिशो जोहि इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः सप्तशतीं समारब्धो वरमाप्नोति निश्चिताय नमः ओम शुद्धाय नमः ओम शुद्धे नमः ओम विधाय नमः ओम विधाय नमः ओम शंखाय नमः ओम चक्राय नमः ओम गदाय नमः ओम खड्गाय नमः ओम खड्गाय नमः इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः सप्तशतीं श्री महासरस्वती देवता श्री जगदम्बा प्रीत्यर्थं सप्तशती पठंग जपे विनियोग ओम मार्कण्डेय उवाच ओम विशुद्ध ज्ञान देहाय निवेदी दिव्य चक्षुषे श्रेय प्राप्ति निमित्ताय नमः समार्धधारिणे सर्वमेतद् विजानीयान् मन्त्रनामोऽपि किलकं सोऽपि क्षेममवाप्नोति सततं जप तत्परः सिद्धन्तु चाटनादीनि कर्माणि सकलान्यपि एतेन स्तुवतं देवीं स्तोत्रवृन्देन भक्तितः न मन्त्रो नौषधं तस्य न किञ्चिदपि विद्यते विना जपेन सिद्धेत्तु सर्वमुच्चाटनादिकं समग्राण्योऽपि सत्सन्ति लोकशङ्कमिमं हर कृत्वा निमन्त्रयामास सर्वमेवमिदं शुभम् स्तोत्रं वै चण्डिकायास्तु तच्च गुज्जं चकारस समाप्नोति सुपुण्येन तं यथा वह्निमन्त्रिणं सोऽपि क्षेममवाप्नोति सर्वमेव न संशयः कृष्णायं मा चतुर्दश्यामष्टम्यं समाहिता तदति प्रतिगृह्णाति नन्नतैष प्रसीदति इत्थं रूपेण किलेन महादेवेन किलीतं यो निष्किल्लं विधायैनं चण्डीं जपति नित्यश स सिद्ध स गण सौत गन्धर्व जयते ध्रुवं न चैवापाटवं तस्य भयं कापि न जायते नापमृत्युवशं याति मृते च मोक्षमप्नुयात् ज्ञात्वा प्रारब्ध कुर्वीत इह कुर्वाणो विनश्यति ततो ज्ञात्वैव सम्पूर्णमिदं प्रारब्धते बोधै सौभाग्यादि च यत्किञ्चित् दृश्यते ललनाजने तत्सर्वं तत्प्रसादेन तेन जप्यमिदं शुभम् चानैस्तु यप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्यकै भवत्येव समग्रापि ततः प्रारब्धमेव तत् ऐश्वर्यं तत्प्रसादेन सौभाग्यारोग्यमेव च शत्रुहानि परमोक्ष स्तूयते सा न किञ्जनै चण्डिकां हृदयेनापि यस्मरेत् सततं नरः हृदं काममवाप्नोति हृदि देवी सदा वसेत् अग्रतूं महादेव प्रीतं किलकवारणं निष्कीलं च तथा कृत्ता पठितव्यं समाहूयितै किलकस्तव
तुज्जं परमं लोके सर्वरक्षाकरणीनं यन्नो कस्यचिदाख्यातं तन्मे ब्रूहि पितामह ब्रह्मवाच अस्ति गुज्यतमं विप्रो सर्वभूतोपकारकं दिव्यास्तु कवचं पुण्यं तत्सिनुष्य महामुने प्रथमं शैलपुत्रीति द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रखण्डेति कुष्माण्डेति चतुर्थकं पंचमं स्कन्दमादेति षष्ठं दत्तायनी तथा सप्तमं कालरत्रीति महागौरीति षष्ठमं नवमं सिद्धिदात्री च नवदुर्गा प्रकीर्तितः उक्तान्यतानि नामानि ब्रह्मणैव महात्मना अग्निना दज्यमानस्तु शत्रुमद्गदारणे विषमे दुर्गमे चैव वायर्थ शरणं गतः न तेषां जाते किञ्चिदशुभं रणसङ्कटे आपदं न च पश्यन्ति शोकदुःखभयङ्करीं यस्तु भक्ता स्मृता नित्यं ते समृद्धिः प्रजायते ये त्वं स्मरन्ति देवेशि रक्षसि तन्न संशय प्रेतसंस्था तु चामुण्डा वराही महिषासुर ऐन्द्रियगजसमारूढा वैष्णवी गरुडासना नारसिंही महावीर्या शिवदूती महाबाला माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपोधरा देवी ईश्वरी वृषवाहना ब्रह्मी हंससमारूढा सर्वभरणभूषिता इत्येता मातरः सर्वा सर्वयोगो समन्विताः नानाभरणशोभट्टा नानारत्नोपशोभिताः श्रेष्ठश्च मुक्तिकै सर्वा दिव्यहार प्रलम्बिभिः इन्द्रनीलैर्महानीलैः पद्मरागैः सुशोभनैः दृश्यन्ते रथमारूढा दिव्यक्रोधसमावृताः शङ्खं चक्रं गदां शक्तिं हलं च मुषलायुधं केटकं तमरं चैव परशुं पाशमेव च कुन्दायुधं त्रिशूलं च शरङ्गमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानां भयाय च धारयन्तावधानित्यं देवानां च हिताय वै नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले मोत्साहे महाभयविनाशिनि त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनि प्राच्यं रक्षतु मामिन्द्रि अग्नित्यामग्निदेवता दक्षिणे भवतु वराहि नैऋत्यं खड्गधारिणि रोदिच्यं वरुणी रक्षेत् वायव्यं मृगवाहिनि उदिच्यं पदगोवेनि वैशान्यं शूलधारिणि ऊर्ध्वं ब्रह्माणि मे रक्षेत् ततस्तद्वैष्णवी तथा एवं दशो दिशो रक्षेत् चामुण्डा शववाहन जया मम व्रतः पातु विजया पातु पृष्ठतः अजिता मां पर्षेतु दक्षिणे च पराजिता शीघ्रं मे तुतिनी रक्षेतु मामर्दिनी भवस्थिता मलाधरी ललाटे च भ्रुवौ रक्षति यशस्विनी नेत्रयोश्चित्रनेत्रा च यमो घण्टातु पर्षके त्रिनेत्रा च त्रिशूलेन भुवर्मध्ये च चण्डिका शङ्किनी चक्षुषर्मध्ये श्रोत्रयोर्तार्वासिनी कपालिका रक्षेत् कर्णमूले तु शङ्करी नासिकायां सुगन्धा च उत्तरष्टे च चर्चिका अधरे चमृता वाला जिह्वायां च सरस्वती दन्तां रक्षतु कौमारी कण्ठदेशे तु चण्डिका घण्टिकां चित्रघण्टा च महामाया च तालुके कमक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गलं ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवा वही कण्ठे दौलिकां नलपूवरी स्कन्धयोः कर्गिणी रक्षेत् बाहु मे वज्रधारिणी हस्तयोर्दण्डिनी रक्षेत् अम्बिका चङ्गुलीषु च नखण्डशूलेश्वरी रक्षेत् कुक्षौ रक्षेत् वरेश्वरी स्तनौ रक्षेत् महादेवी मनः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कमिनी रक्षेत् गुज्जं गुज्जेश्वरी तथा मेढ्रं रक्षतु दुर्गन्धा पायुं मे गुज्जवाहिनी कट्टं भगवती रक्षेत् उरु मे मेघवाहन जङ्घे महाबला रक्षेत् जानू मदमनायिका गुलाफयोर्नारसिंही च पादपृष्ठे तु कौशिकी पादाङ्गुलिः श्रीधरी च तरं पतलवासिनी नखन्तं श्राकराली च केशंश्चैवर्धकेशिनी रोमकुपेषु कौमारी त्वचं योगेश्वरी
परमेश्वरी तथा रक्तमज्जावसानं सन्नस्तिमिदांसि पार्वती अंतराणि कालरात्रि च पित्तं च मुकुटेश्वरी पद्मवती पद्मकोशे कपे चूड़ामणिस्तथा ज्वालामुखी नौकज्वाला मविद्या सर्वसन्धिषु शुक्रं ब्रह्माणि मे रक्षेच्छां छत्रेश्वरी तथा ओंकारं मनोबुद्धिं रक्षन् मे धर्मधारिणी प्राणापानो तथा व्यानो मुदानं च समानकं वज्रहस्ता च मे रक्षत् प्रणन् कल्याण शोभन रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी स्वत्तं रजस्तमश्चैव रक्षन्नारायणी सदा आयु रक्षतु वाराहि धर्मं रक्षतु पार्वती यश कीर्तिं च लक्ष्मीं च सदा रक्षतु वैष्णवी गोत्रमिन्द्राणि मे रक्षत् पशून् रक्षेच्च चण्डिका पुत्रान् रक्ष्मे महालक्ष्मीर्भाज्यं रक्षतु भैरवी धनेश्वरी धनं रक्षेत् कौमारी कन्यकां तथा पन्थानं सुपदा रक्षन् वर्गं क्षमं करी तथा राजद्वारे महालक्ष्मीर्बीजया सर्वतः स्थिता रक्षाहीनं तु यत्स्थानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी सर्वरक्षाकरं पूर्णं कवचं सर्वदा जपेत् इदं रहस्यं विप्रर्षे भक्त्या तवो मयोदितं पादमेकं न गच्छेत्तु यदिच्छेच्छु ममात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकालिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्तः संग्रामेश्व पराजितः त्रैलोक्ये तु भवेत् पूज्य कवचेनावृतः पुमान् इदं तु दिव्या कवचं देवानामपि दुर्लभं यः पठेत् प्रयतो नित्यं त्रिसन्धं सद्वयान्वितः दैविकला भवेत् तस्य त्रैलोक्ये च पराजितः जीवेत् वर्षशतं संक्रमोपं मृत्यु विवर्जितः नश्यन्ति व्याधयः सर्वे लुता विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चैव यद्विषम् विचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भुजरा खेचरश्चैव कुलोजश्च पदेशिका सहजा कुलजा माला ढकिनी शकिनीस्तथा अन्तरिक्षचरा घोरा ढकिन्नश्च महारव ग्रहो भूत पिशाचश्च यक्ष गन्धर्व राक्षस ब्रह्म राक्षस वेदालः कुष्माण्डा भैरवादयः नश्यन्ति दर्शनतस्तस्य कवचेनावृतो हि अनन्योतिर्भवेत् जाग्मस्तेजो वृद्धि परा भवेत् कीर्ति यशो वृद्धि भवेत् मनोन्नति भवेत् रत्न तेजो वृद्धि परा भवेत् यशो वृद्धिर्भवेत् पुंसं कीर्तिवृद्धिश्च जायते तस्मात् जपेत् सदा भक्तः कवचं कामदं मुने जपेत् सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा निर्विघ्नेन भवेत् सिद्धिश्चण्डीजप समुद्भवा यावद् मण्डलं दत्ते शैलवनकाननं तावत् तिष्ठति मेदिन्नं सन्तति पुत्रपौत्रीकी देहन्ते परमं स्थानं सुरैरोपि सुदुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः तत्र गच्छति गत्वासौ पुनश्चागमनं नहि लभते परमं स्थानं शिवेन समतां व्रजेत् इति मार्कण्डेय पुराणे हरिहर ब्रह्म विरचितं देवी कवचं विश्वावधीश्योधीत पूर्वप्रायमूर्तानि वत निबुद्धतः